कवचस्तोत्रम्। हरि ओम्। नरसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा, सर्वरक्षकरं पुण्यं सर्वोपद्रवनाशनं, सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकम्। ध्यात्वा नरसिंहं देवेशं हेमसिंहासनस्थितं, विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभं, लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं, चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं, सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं, तप्तकाञ्चनसङ्काशं पीतनिर्मलवाससं, इन्द्रादीसुरमौलिष्टः स्फुरन्माणिक्यदीप्तिभिः, विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः, गरुत्मता च विनयात् स्तूयमानं मुदान्वितं, स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत्। नरसिंहो मे शिरः पातु लोकरक्षार्थसम्भवः, सर्वगोपीस्तम्भवासः फलं मे रक्षतु ध्वनिम्। नरसिंहो मे दृशो पातु सोमसूर्याग्निलोचनः, स्मृतं मे पातु नृहरिः मुनिवार्यस्तुतिप्रियः। नासं मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः, सर्वविद्याधिपः पातु नरसिंहोरासनं मम। वक्त्रं पातु इन्दुवदनं सदा प्रह्लादवन्दितः, नरसिंहः पातु मे कण्ठं स्कन्दो भूभृद् अनन्तकृत्, दिव्यास्त्रशोभितभुजः नरसिंहः पातु मे भुजौ। करो मे देववरदो नरसिंहः पातु सर्वतः, हृदयं योगिसाध्यश्च निवासं पातु मे हरिः। मध्यं पातु हिरण्याक्ष वक्षकुक्षि मे पातु नृहरिः, स्वनाभिब्रह्मसंस्तुतः। ब्रह्माण्डकोटयः कट्यां गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपदृक्। उरु मनोभवः पातु जानूनी नररूपदृक्, जज्ञे पातु धराभार हर्ता योऽसो नृकेसरी। सुरराज्यप्रदः पातु पादो मे नृहरीश्वरः, सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनुम्। मनोग्रहपूर्वतः पातु महावीराग्रजोऽग्नितः, महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतः। पश्चिमे पातु सर्वेशो दिशतो मुखः, नरसिंहः पातु वायव्यां सौम्यां भूषणविग्रहः। ईशान्यं पातु भद्रो मे सर्वमङ्गलदायकः, संसारभयतः पातु मृत्योर्मृत्युर्नृकेसरी। इदं नरसिंहकवचं प्रह्लादमुखमण्डितं, भक्तिमान् यः पठेन्नित्यं सर्वपापैः प्रमुच्यते। पुत्रवान् धनवान् लोके दीर्घायुरुपजायते, यं यं कामयते कामं तं तं प्राप्नोत्यसंशयम्। सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत्। भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणम्, वृश्चिकोरगसम्भूता विशापहरणं परम्। ब्रह्मराक्षसयक्षाणां दूरोत्सारणकारणम्, भुजे वा तलपात्रे वा कवचं लिखितं शुभम्।
करमूले धृतं येन सिद्ध्येयुः कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वम् एव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्नियतो नरः सर्वमङ्गलमङ्गल्यं भुक्तिं मुक्तिं च विन्दति 32 पठेत् शुद्धात्मनां नृणां कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिप्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिर्मन्त्रणां तिलकं विन्यसेद्यस्तु तस्य ग्रहभयं हरेत् 3 जपमानस्तु दत्तं वार्याभिमन्त्र च प्रसयेद्यो नरो मन्त्रं नृसिंहध्यानमाचरेत् तस्य रोगः प्रणश्यन्ति ये च स्युकुक्षिसम्भवाः गर्जन्तं गार्जयन्तं निजभुजपतलं स्फोटयन्तं हतन्तं रूप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं पूर्णयन्तं करनिकरशते दिव्यसिंहं नमामि गर्जन्तं गार्जयन्तं निजभुजपतलं स्फोटयन्तं हतन्तं रूप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं पूर्णयन्तं करनिकरशतैर्दिव्यसिंहं नमामि गर्जन्तं गार्जयन्तं निजभुजपतलं स्फोटयन्तं हतन्तं रूप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं पूर्णयन्तं करनिकरशतैर्दिव्यसिंहं नमामि इति श्रीब्रह्माण्डपुराणे प्रह्लादोक्तं श्रीनरसिंहकवचं सम्पूर्णम् श्री नरसिंह जय जय श्री नरसिंह प्रह्लादेश जय पद्मा मुखा पद्मा भृंगा उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीष्णं भद्रं मृत्योर्मृत्योर्नमाम्यहम् श्री नरसिंह जय जय श्री नरसिंह प्रह्लादेश जय पद्मा मुखा पद्मा भृंगा उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीष्णं भद्रं मृत्योर्मृत्योर्नमाम्यहम् श्री नरसिंह जय जय श्री नरसिंह प्रह्लादेश जय पद्मा मुखा पद्मा भृंगा उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीष्णं भद्रं मृत्योर्मृत्योर्नमाम्यहम् हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे हरे